श्री श्रीगुरुराघवेन्द्र अष्टोत्तरशतनामावळि ॐ स्ववाग्देवता स्ववाग्देवतासरिसद्भक्तविमलीकर्त्रे नमः ॐ श्रीराघवेन्द्राय नमः ॐ सकलप्रदात्रे नमः ॐ क्षमासुरेन्द्राय नमः ॐ स्वपादभक्तपाद्रिभेदनदृष्टिव्रजाय नमः ॐ हरिपादपद्मनिषेवणालब्धसर्वसम्पदे नमः ॐ देवस्वभावाय नमः ॐ दिविजद्रुमाय नमः ॐ भव्यस्वरूपाय नमः ॐ सुखधैर्यशालिने नमः ॐ दुष्टनिग्रहकर्त्रे नमः ॐ दुस्तीर्णोपप्लवसिन्धुसेतवे नमः ॐ विद्वत्परिज्ञेयमहाविशेषाय नमः ॐ सन्तानप्रदायकाय नमः ॐ तापत्रयविनाशकाय नमः ॐ चक्षुप्रदायकाय नमः ॐ हरिचरणसरोजरजोभूषिताय नमः ॐ दुरितकानदावभूताय नमः ॐ सर्वतन्त्रस्वतन्त्राय नमः ॐ श्रीमध्वमतवर्धनाय नमः ॐ सततसन्निहिताशेषदेवतासमुदायाय नमः ॐ सुधीन्द्रवरपुत्रकाय नमः ॐ श्रीवैष्णवसिद्धान्तप्रतिष्ठापकाय नमः ॐ यतिकुलतिलकाय नमः ॐ ज्ञानभक्ति आयुरारोग्यसुपुत्रादिवर्धनाय नमः ॐ प्रतिवादिमातङ्गकण्ठीरवाय नमः ॐ सर्वविद्याप्रवीणाय नमः ॐ दया दाक्षिण्यवैराग्यशालिने नमः ॐ श्रीरामपादाम्बुजासक्ताय नमः ॐ श्रीरामदासपदासक्ताय नमः ॐ श्रीरामकथासक्ताय नमः ॐ दुर्वादिद्वान्तरवये नमः ॐ वैष्णवेन्दीवरेन्दवे नमः ॐ शापानुग्रहशक्ताय नमः ॐ अगम्यमहिम्ने नमः ॐ महायशसे नमः ॐ श्रीमध्वमतदुग्धाब्धिचन्द्रमसे नमः ॐ पदवाक्यप्रमाणपारावारपारङ्गताय नमः ॐ योगीन्द्रगुरवे नमः निलयाय नमः ॐ परमहंसपरिव्राजकाचार्याय नमः ॐ समग्रटीकाव्याख्याकर्त्रे नमः ॐ चन्द्रिकाप्रकाशकारिणे नमः ॐ सत्यादिराजगुरुवे नमः ॐ भक्तवत्सलाय नमः ॐ प्रत्यक्षफलदाय नमः ॐ ज्ञानप्रदाय नमः ॐ सर्वपूज्याय नमः ॐ तर्कताण्डवव्याख्याकर्त्रे नमः कृष्णोपासकाय नमः ॐ कृष्णद्वैपायनसुहृदे नमः आयानुवर्तिने नमः ॐ निरस्तदोषाय नमः ॐ निरवद्यवेषाय नमः ॐ प्रत्यर्दिमूकत्वनिधानभाषाय नमः ॐ यमनियमासनप्राणायामप्रत्याहारध्यानधारणसमाध्य अष्टाङ्गयोगानुष्ठाननियमाय नमः ॐ साङ्गाम्नाय कुशलाय नमः ॐ ज्ञानमूर्तये नमः तपोमूर्तये नमः जपप्रख्याताय नमः ॐ दुष्टशिक्षकाय नमः ॐ शिष्टरक्षकाय नमः ॐ टीकाप्रत्यक्षरार्थप्रकाशकाय नमः ॐ शैवपाषण्डध्वान्तभास्कराय नमः रामानुजमतमर्दकाय नमः ॐ विष्णुभक्ताग्रेसराय नमः ॐ सदोपासितहनुमते नमः ॐ पञ्चभेदप्रत्यक्षस्थापकाय नमः ॐ अद्वैतमूलनिकृन्तनाय नमः कुष्ठादिरोगनाशकाय नमः अग्रसम्पत्प्रदात्रे नमः ॐ ब्राह्मणप्रियाय नमः ॐ वासुदेवचलप्रतिमाय नमः ॐ कोविदेशाय नमः ॐ बृन्दावनरूपिणे नमः ॐ बृन्दावनान्तर्गताय नमः ॐ चतुरूपाश्रयाय नमः ॐ निरीश्वरमतनिवर्तकाय नमः ॐ सम्प्रदायप्रवर्तकाय नमः जयराजमुख्याभिप्रायवेत्रे नमः ॐ भाष्यटीकाद्यविरुद्धग्रन्थकर्त्रे नमः ॐ सदा स्वस्थानक्षेमचिन्तकाय नमः ॐ काषाय चेलभूषिताय नमः ॐ दण्डकमण्डलमण्डिताय नमः ॐ चक्ररूपहरिनिवासाय नमः ॐ लसदूर्ध्वपुण्ड्राय नमः ॐ गात्रधृतविष्णुधराय नमः ॐ सर्वसज्जनवन्दिताय नमः ॐ मायीकर्मन्दिमतमर्दकाय नमः ॐ वादावल्यर्थवादिने नमः सांशजीवाय नमः ॐ माध्यमिकमतवनकुठाराय नमः ॐ प्रतिपदं प्रत्यक्षरं भाष्यटीकार्थग्राहिणे नमः ॐ अमानुषनिग्रहाय नमः कन्दर्पवैरिणे नमः वैराग्यनिधये नमः ॐ ट्टसङ्ग्रहकर्त्रे नमः ॐ दूरीकृत अरिषड्वर्गाय नमः ॐ भ्रान्तिलेशविधुराय नमः ॐ सर्वपण्डितसम्मताय नमः ॐ अनन्तबृन्दावननिलयाय नमः ॐ स्वप्नभाव्यर्थवक्त्रे नमः ॐ यथार्थवचनाय नमः ॐ सर्वगुणसमृद्धाय नमः ॐ अनाद्यविच्छिन्नगुरुपरम्परोपदेशलब्धमन्त्रजप्त्रे नमः ॐ धृतसर्वधृताय द्रुत नमः ॐ राजाधिराजाय नमः ॐ गुरुसार्वभौमाय नमः ॐ श्री मूलरामार्चक यतीन्द्राय नमः इति श्रीराघवेन्द्र श्री अष्टोत्तरशतनामावली सम्पूर्णम्